ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಎಷ್ಟೋ ವರ್ಷದ ನಂತರ ಇಂತಹ ಅಷ್ಟಮಿ ಬಂದಿದೆ. ನಾನು ಯಾಕೆ ಹೀಗೆ ಹೇಳ್ತಿರೋದಂದ್ರೆ, ಇವತ್ತು ಭಾನುವಾರದ ದಿನ ಅಷ್ಟಮಿ ತಿಥಿ ಬಂದಿದೆ. ಇಷ್ಟೇ ಅಲ್ಲದೆ ಇವತ್ತು ಇಡೀ ದಿನ ಧನಿಷ್ಠ ನಕ್ಷತ್ರವಿದೆ ಹಾಗೂ ಇಂದು ಶುಕ್ಲಯೋಗ ಮತ್ತು ಬ್ರಹ್ಮಯೋಗಗಳ ಸಂಯೋಗವಾಗಿದೆ. ಈ ಪವಿತ್ರ ದಿನ ನಾವು ಶ್ರೀ ಕ್ಷೇತ್ರಪಾಲ ಕಾಲಭೈರವ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಬೀಜ ಮಂತ್ರಗಳನ್ನೊಳಗೊಂಡಿರುವ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿ ಮತ್ತು ವಿಶ್ವಾಸದಿಂದ ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅನಿಷ್ಟ ಮತ್ತು ಆಪತ್ತುಗಳಿಂದ ರಕ್ಷಣೆ ದೊರೆಯುತ್ತದೆ. ಆಧ್ಯಾತ್ಮಿಕ ಪಥದಲ್ಲಿ ಯಾವುದೇ ಬಾಧೆ ಬರುವುದಿಲ್ಲ. ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳು ಹತ್ತಿರವೂ ಸುಳಿಯುವುದಿಲ್ಲ. ಸಂಕಟಗಳು ನಾಶವಾಗುತ್ತವೆ, ದುಃಖ ದೂರವಾಗುತ್ತದೆ, ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ತಾಪತ್ರಯಗಳು ನಾಶವಾಗುತ್ತವೆ. ಇವತ್ತು ಬರೀ ಇದೊಂದು ಕೆಲಸ ಮಾಡಿ, ಕಷ್ಟಗಳು ಬರುವ ಮೊದಲೇ ನಾಶವಾಗುತ್ತವೆ. ಇವತ್ತು ಕಾಲಭೈರವ ದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಅಥವಾ ಶಿವದೇವರ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ, ಶುದ್ಧ ಎಳ್ಳೆಣ್ಣೆಯಿಂದ ದೀಪ ಹಚ್ಚಿ, ದೇವರಿಗೆ ಏಳು ಪ್ರದಕ್ಷಿಣೆ ಹಾಕಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿ ಬನ್ನಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಮಾರುತಿ ಅನ್ನುವ ಅರ್ಥ ಕೊಡುವ ಇನ್ನೊಂದು ಹೆಸರು ಯಾವುದು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಸಿ ವಾಯುಪುತ್ರ. ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಅಂಬಿಕಾ ಕಿಲ್ಲಿ. ಅಂಬಿಕಾ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕೃಷ್ಣ ಪಕ್ಷದಲ್ಲಿ ಬರುವ ಅಷ್ಟಮಿಯನ್ನು ಏನೆಂದು ಕರೆಯುತ್ತಾರೆ? ಎ ದುರ್ಗಾಷ್ಟಮಿ, ಬಿ ಕಾಲಾಷ್ಟಮಿ, ಸಿ ಸೀತಾಷ್ಟಮಿ, ಡಿ ಬ್ರಹ್ಮಾಷ್ಟಮಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿಯುತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಅಷ್ಟಮಿ ವಿಶೇಷ ಕಾಲಭೈರವ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ಕ್ಷೇತ್ರಪಾಲ ಕಾಲಭೈರವಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां। ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां। ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां। ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां। ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां। ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं क्षं क्षेत्रपालाय कालभैरवाय नमः।